इदं विष्णुर्विचक्रमे तेजानिदले परम् पत्नी कलत्र पीडोपशान्तये शुक्रन्ते अन्यद्जलन्ते अन्यद्विजरूपे अहानीत्यो विभासे विश्वाहिमाया अवसिष्ठधाव भद्राते पूजन्निहरातिरस्तु यदास्यार्यादे तव प्रणीते तव शूरा शर्माणां विभासन्ति कवयसु यज्ञः अधिदेवता प्रत्यधिदेवता सहित शुक्रग्रहमावायामि स्थापयामि पूजयामि शनि अरिष्टेतु सम्प्राप्ते शनि पूजां चकारये शनि ध्यानं प्रवक्ष्यामि क्रियमाणस्य प्राणपीडोपशान्तये संकल्पितानां अधिदेवता प्रत्यधिदेवता सहित यजमानस्य सकल अपमुच्य दोष निवृत्ति सिद्ध्यर्थं सकल प्रयाण सुख प्रयाणता सिद्ध्यर्थं अधिदेवता प्रत्ययदेवता सहित शनेश्वर ग्रह राजने विनियोगः राहु अरिष्टे संप्राप्ते राहु पूजां चकारये राहु ध्यानं प्रवक्ष्यामि यजमानस्य चक्षु नेत्र बाल पीडोपशान्तये ओम कयानश्चित्रारोते कयासजश्रयामृता आयनो पृष्ठे क्रमेयसं मातरं पुरः पितरं चक्रयन् सुवः नमो अस्तु सर्वेभ्यो एके च पृथिवी मनो ये अन्तरिक्ष एतेभ्यः सर्वेभ्यो नमः यजमानस्य सकल सर्वग्रह दोष निवृत्ति सिद्ध्यर्थं अधिदेवता प्रत्यधिदेवता सहित राहु ग्रहमावायामि स्थापयामि पूजयामि केतु ग्रहं केतु अरिष्टेतु सम्प्राप्ते केतु पूजां चकारये केतु ध्यानं प्रवक्ष्यामि यजमानस्य ज्ञानपीडोपशान्तये ओम केतुं ब्रह्मण्ड केतवे वेशो मर्यादवेशसे समसिद्धिरजायता सचित्र चित्रं चिदयन्तमस्मै चित्रक्षत्रमयोधा चन्द्रं प्रयं पुरवीरं चन्द्रचन्द्राभिर्गुणेते युवस्ता ब्रह्मदेवानां पदवे कवीनां ऋषिर्क्राणां महिषो रुद्राणां सोमा रुद्रानागं स्वतिर्वनानागं सोमः पवित्रमत्येतिरेवन्ना सकल सद्बुद्धि सिद्ध्यर्थम अज्ञान दोष निवृत्ति सिद्ध्यर्थम अधिदेवता प्रत्यधिदेवता सहित केतुग्रामावायामि स्थापयामि पूजयामि शुद्धोदकेन स्नापयामि आदित्यानो ग्रहदेवताभ्यो नमः आपो इष्टामयो उपस्थानो ऊर्जे ददातनः महेरणाय यक्षसे यो शिवतमो नमस्ते भाले देनः उषदेव मातरः तस्मा अरङ्गमामवो यस्यक्षयाय जन्मदा आपो जनयता जनः शुद्धोदकेन स्नापयामि अविवस्त्रा निक्षापीतेन सुदगा पूजमानाः अभिचन्द्रा वर्तमेनो हिरण्यविश्वानादनो देवसोमः वस्त्रार्थेक्षदानं धारयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेः सायं पुरस्तात् आयुष्यमग्रं प्रथमं च शुभ्रं यज्ञोपवीतं बलमस्तु देवः यज्ञोपवीतार्थेक्षदानं धारयामि गन्धद्भारां तुलादृशां नित्यपुष्टां करीक्षणीं ईश्वर
श्रीगन्धानि विलेपयामि हरिद्रापीत संयुक्ता वस्त्राभरणदीपकं निवेदनं च ताम्बूलम् अर्चनं दष्टमं भवेत् हरिद्राणि विलेपयामि कुङ्कुमं काञ्चनं दिव्यं कामिन्यां कामसम्भवं कुङ्कुमेनाचितच्छम्भो अधशान्तिं प्रेक्ष्य मे अलङ्करणार्थम् आवरणार्थं हरिद्रा कुङ्कुमचूर्णानि समर्पयामि पुष्पैः पूजयामि अक्षतान्दवलां दिव्यां किरतण्डुलविश्रुताम् अर्पयामि महाभक्त्या प्रसीद नवग्रह आदित्याय नवग्रहदेवताभ्यो नमः ओम आदित्याय नमः ओम सोमाय नमः ओम मंगलाय नमः ओम बुधाय नमः ओम गुरवे नमः ओम शुक्राय नमः ओम शनेश्वराय नमः ओम राहवे नमः ओम केतवे नमः आदित्याय नवग्रहदेवतायै नमो नमः धूपं वनस्पतिरसोपेतो धूपोऽयं दिव्यधूपमाग्रापयामि प्रत्यक्षदीपं दर्शयामि नैवेद्यम् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् आदित्यानवग्रहदेव अवसरार्थं कदलीफल कमलाफल काश्मीरफल महानैवेद्यं निवेदयामि ॐ प्राणाय स्वाहा ॐ पानाय स्वाहा ॐ ध्यानाय स्वाहा ॐ ध्यानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे नमः मध्ये मध्ये पानीयानि समर्पयामि हस्तोपादौ प्रक्षालयामि हस्तपादोक्षान्तरं शुद्धाचरणानि समर्पयामि ॐ पूगीफलस्य कर्पूरै नागवल्लेदलेरुदं मुक्ताचूर्णस्वायुक्तं ताम्बूलं प्रतिष्ठितं ताम्बूलार्थे अक्षतानि धारयामि ॐ साक्षात् सूर्य भगवान नमस्कारान् कुर्यात् आवो राजा नमद्गरस्य रुद्रगुं होतारगुं सत्यैलगुं रोदस्यो अग्निं पुरातनयित्वा रचितादिन्यरूपमसे कृणोद्भवम् दिव्यमन्त्रपुष्पाणि मनःपूर्वक नमस्कारान् समर्पयामि आदित्यानवग्रह चित्रमाचार्यं चामरं बीजं नित्यं दर्शनं गीतमानारोग्यानारोग्यं अश्वानारोग्यं गजानारोग्यं समस्त राजोपचार भक्तोपचार मंत्रोपचार यंत्रोपचार वेदोपचार सर्वोपचार पूजां समर्पयामि तदंगर्तेन वीरकी तरह अम्मवारी अक्षंत लक्ष्मी नारायण देवताभ्यो नमः धनलक्ष्मी देवताभ्यो नमः प्रार्थना पूर्वक नमस्कारान् करोमि ओम चतुर्भुजे चंद्रकलावतंसे कुचोन्नते कुङ्कुमरागशोणे प्रेक्षुपाशाङ्कुशपुष्पभानस्ते नमस्ते जगदेकमाता ध्यायामि ध्यानं समर्पयामि ओम श्री धनलक्ष्मी देवी देवताभ्यो नमो नमः अयं श्रद्धలు ఒక పుష్పం తీసుకోండి అమ్మవారి ధ్యానం చేసుకోండి ఓం లక్ష్మీం క్షీర సముద్రరాజతనయాం శ్రీరంగరామేశ్వరీం ఆశీర్వోద సమస్త దేవవనితాం లోకైకదీపాం పురాం శ్రీమన్మండకాక్షరబ్ధ విమల బ్రహ్మేంద్ర గంగావదాం త్వాం త్రైలోక్యగుణం వినేం సరసిజాం వందే ముకుందం ప్రియాం शुद्धलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मी च प्रसन्ना मम सर्वदा ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं ध्यातवेदो ममावह ओम श्री धनलक्ष्मी देवी देवताभ्यो नमो नमः ध्यायामि ध्यानं समर्पयामि
समर्पयामि ओम लक्ष्मीमनुपगामिनी यस्यां हिरण्यं विन्देयं कामश्वं पुरुषाः ओम श्री धनलक्ष्मी देवी देवताभ्यो नमो नमः आवाहयामि आसनं समर्पयामि ओम कांसो रजवत्यां हस्तिनाथ प्रबोधिनीं श्रियं देवी कुमस्वये श्रीर्वाणोषधाम् ओम श्री धनमहालक्ष्मी देवी देवताभ्यो नमो नमः पंचामृतस्नानं समर्पयामि हरिः ओम आप्यायस्व समेत ते विश्वदस्समृष्ट्यो धवापादस्य संगते ओम आपोहिष्टाभ्य भुवस्तानभुर्जे ददातना महेदनाय चक्षसे यो शिवतमोदसा तस्य पंचामृतस्नानं समर्पयामि पंचामृतस्नानानन्तरं शुद्ध आचमनीयं समर्पयामि शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानानन्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रयुग्मं समर्पयामि वस्त्रयुग्मार्थे गन्धं दद्वागामसरादशां नित्यपुष्टां करेशने ईश्वरे गुं सर्वभूतानां त्वामिहोपह्वये श्रियो वस्त्रयुग्मं समर्पयामि यज्ञापवीतं समर्पयामि यज्ञापवेदं परमं पवित्रं प्रजापति सहजं पुरस्तात् ओम यज्ञापवेदं समर्पयामि यज्ञापवेदं परमं पवित्रं प्रजापति सहजं पुरस्तात् आयुष्यमग्रं प्रथमं चतुर्थं यज्ञापवेदं फलमस्तु तेजः यज्ञोपवीत उपवीतावसरार्थम् अक्षतान् समर्पयामि रत्नखचित सिंहासनं समर्पयामि अवसरार्थम् अक्षतान् समर्पयामि गन्धान् धारयामि गन्धान् समानं द्राक्षयामि नित्यपुष्टाङ्करीषिणी ईश्वरेयं सर्वभूतानां त्वामिहोपह्वये श्रियो महालक्ष्मी देवी देवताभ्यो नमो नमः गन्धान् धारयामि हरिद्राचूर्णानि विलेपनं समर्पयामि हरिद्राचूर्णेन कुङ्कुमविलेपनं समर्पयामि अक्षतान् समर्पयामि अदपुष्पैः पूजयामि अम्मा మీరు కుంకుమ ఇయ్యండి సార్ పుష్పాలు ఇస్తారు ఓం శ్రీ ధనమహాలక్ష్మి దేవి దేవతాభ్యో నమో నమః ఓం ప్రకృత్యై నమః ఓం విద్రుత్యై నమః ఓం విద్యాయై నమః ఓం సర్వభూతహితప్రదాయ నమః ఓం శ్రద్ధాయ నమః ఓం విభూత్యై నమః ఓం సురభ్యై నమః ఓం పరమాత్మికాయ నమః ఓం వాచై నమః ఓం పద్మాలయాయ నమః ఓం పద్మాయ నమః ఓం శుచ్యై నమః ఓం స్వాహాయ నమః ఓం స్వదాయ నమః ఓం సుదాయ నమః ఓం ధన్యాయ నమః ఓం హిరణ్మయే నమః ఓం లక్ష్మీ నమః ఓం నిత్యపుష్టాయ నమః ఓం విభావత్యే నమః ఓం ఆదిత్యే నమః ఓం నిత్యే నమః ఓం దీప్తాయ నమః ఓం వత్సాయ నమః ఓం వసుదారణ్యే నమః ఓం కమలాయ నమః ఓం కాంతాయ నమః ఓం కామాక్షే నమః ఓం క్రోధసంభవాయ నమః ఓం అనుగ్రహపరాయ నమః ఓం
सर्वव्याधिये नमः ओम धर्मनिलयाय नमः ओम करुणाय नमः ओम लोकमात्रे नमः ओम पद्मप्रियाय नमः ओम पद्महस्ताय नमः ओम पद्माक्षे नमः ओम पद्मसुन्दर्ये नमः ओम पद्मोद्भवाय नमः ओम पद्ममुख्ये नमः ओम पद्मनाभप्रियाय नमः ओम रमाय नमः ओम पद्ममालपदाय नमः ओम देव्ये नमः ओम पद्मिन्ये नमः ओम पद्मकण्डिन्ये नमः ओम पुण्यकण्डाय नमः ओम सुप्रसन्नाय नमः ओम प्रसादाय नमः ओम प्रभाय नमः ओम चंद्रवदनाय नमः ओम चंद्राय नमः ओम चंद्रसहोदर्ये नमः ओम चंद्रभुजाय नमः ओम चंद्ररूपाय नमः ओम इंद्राय नमः ओम यदुशीतलाय नमः ओम आरदये नमः ओम पुष्ट्ये नमः ओम शिवाय नमः ओम शिवकर्ये नमः ओम सत्ये नमः ओम विमलाय नमः ओम विश्वजनये नमः ओम दुष्टे नमः ओम नारायणाय नमः ओम रीतपुष्करे नमः ओम शान्ताय नमः ओम शुक्लमाल्यामलाय नमः ओम श्री नमः ओम भास्करये नमः ओम बिल्वलयाय नमः ओम वरारोहाय नमः ओम यशस्विन्ये नमः ओम वसुन्धराय नमः ओम उदाराङ्गाय नमः ओम हरिये नमः ओम हेममालिन्ये नमः ओम धनुजाय नमः ओम सिद्धये नमः ओम श्रेयोयाय नमः ओम शुभप्रियाय नमः ओम नृपवेश्वरानन्दाय नमः ओम वरलक्ष्मी नमः ओम वसुप्रदाय नमः ओम शिवाय नमः ओम हिरण्यप्राकाराय नमः ओम समुद्रतनयाय नमः ओम जयाय नमः ओम मंगलाय नमः ओम देव्ये नमः ओम विष्णुवक्षस्थलाय नमः ओम विष्णुपत्ने नमः ओम प्रसन्नाक्षे नमः ओम नारायणसमाश्रिताय नमः ओम दारिद्र्यवंशे नमः ओम देव्ये नमः ओम सर्वभद्रवारिण्ये नमः ओम महादुर्गाय नमः ओम महाकाल्ये नमः ओम रत्नाशिवात्मिकाय नमः ओम त्रिकालज्ञानसम्पन्नाय नमः ओम भुवनेश्वर्ये नमः श्रीधनमहालक्ष्मीदेवदेवताभ्यो नमो नमः पुष्पैः पूजयामि दिव्यपरिमलधूपमाग्रापयामि धूपम् दशाङ्गुलं दुग्गुलोपेतं सुगन्धं सुमनोहरम् आग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यता श्रीधनमहालक्ष्मीदेवदेवताभ्यो नमो नमः सा धूपमाग्रापयामि साक्षात् प्रत्यक्षदीपं दर्शयामि दीपं ज्योति परब्रह्म दीपं ज्योति जनार्दन दीपो हरति मे पापं पूजा दीपं नमोस्तुते साक्षात् प्रत्यक्षदीपं दर्शयामि धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि नारिकेलफलोदकेन नैवेद्यम् క్షీరాన్నము దాని నుంచి మీరు తాంబూలం అంటే తాంబూలమే పెట్టండి. ఇదంటే ఇది వస్త్రం అంటే వస్త్రమే పెట్టండి. మళ్ళీ వస్తున్నాయి కదా. ఆ తర్వాత నేను ధూపం అంటేనేమో ధూపం పెట్టించాను. అదే అన్నీ ఉన్నాయి కదా మన దగ్గర. ఏమైనా గుర్తుగారు తీసుకోండి. మనం తర్వాత మాట్లాడాను. నమస్కారం దీపావళి శుభాకాంక్షలు. విడిదిగాండి సార్. టైం టు టైం మెయింటైన్ చేస్తారు. మరాఠీ ఫ్రీడనే పెట్టాము.
మిక్స్డ్ పెట్టాలి. మరి అందరికి కావాలన్నా నేను నచ్చింది నాకు నచ్చద్దా? అందుకనే పేడ పెట్టాం. అందుకే ఆల్ మిక్స్ ఉంటుంది. ఆల్ మిక్స్ ఉంటే మరి నాకు అదే కావాలి, నీకు అదే కావాలి. ఒకటే పెట్టాను అనుకో అన్నీ ఒకటే ఉంటుంది. ఆగండి రవీంద్ర గారు. నైవేద్యం ఓం భూర్భువస్సువః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ సత్యం వరేణ్యం వదంతామి అమృతో అమృతవస్తునః ఓం శ్రీ మహాలక్ష్మీదేవి దేవతాభ్యో నమో నమః నారికేల సహిత కదలీ ఫల సహిత కమల ఫల సహిత కాశ్మీర ఫల సహిత క్షీరాన్న సహిత మహానివేదనం సమర్పయామి. ఓం ప్రాణాయ స్వాహా ఓం అపానాయ స్వాహా ఓం వ్యానాయ స్వాహా ఓం ఉదానాయ స్వాహా ఓం సమానాయ స్వాహా ఓం బ్రహ్మణే నమః. మధ్యే మధ్యే ఉదకం సమర్పయామి, ఉత్తరాభూషణం సమర్పయామి, హస్తౌ ప్రోక్షాళయామి, పాదౌ ప్రోక్షాళయామి, ముఖే శుద్ధ ఆచమనీయం సమర్పయామి. తాంబూలం పూగీపళించ కర్పూరే నాగవల్లే ద్రవ్యుతం ముక్తాచూర్ణ సమాయుక్తం మహాలక్ష్మీదేవి దేవతాభ్యో నమో నమః. తాంబూలం సమర్పయామి, తాంబూలార్తే అక్షర పుష్పాన్ని సమర్పయామి. సమర్పయామి దివ్య కర్పూర మంగళ విరాజిత దీపం దర్శయామి. పురుషం మహంతం ఆదిత్యవర్ణం తమసస్తు పారే సర్వాణి రూపాణి విచిత్య తీరా నామాని రూపాణి వర్ణ్యదాస్తే హిరణ్యమాసం వదో పూర్ణం దదాతే మహర్షో తానేతే ఏకదా బ్రహ్మణోహరి ఏకదేవమాయుక్తేనో దదాతే వరదేహ सर्वमंगल मांगल्ये शरण्ये त्र्यंबके देवी नारायणि नमोस्तुते. पंढरपुरा साई बाबा साई बाबा शुद्ध भक्ति चंद्रभागा भाव कुंडलिका जागा कुंडलिका जागा भाव कुंडलिका जागा याहो याहो अवगे जाना करो बाबा जीवन दाना साये जीवन दाना करो बाबा जीवन दाये नाम भाव मागे आगे भाव मागे आगे नाम भाव मागे आगे. नाथ महाराज की जय. आनंद दिव्य कर्पूर मंगल विराजन देवं समर्पयामि. विराजनानन्तरं शुद्धाचमनीयं समर्पयामि. जय बोलो धन महालक्ष्मी माता की जय. बोलो साईनाथ महाराज की जय. बोलो राजाधिराजाय प्रसयसायने वयं वै श्रवणाय कुर्महे हिरण्यवर्णां हरिणीं सुवर्णरजतस्रवां चन्द्रां हिरण्मयीं लक्ष्मीं ध्यातवेदो तां महावहजातवेदो लक्ष्मीमनपकामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीम पक्वये श्रीर्महादेवी रुद्रा कामोर्या हिरण्यप्राकारां तृप्तां तर्पयन्ते पद्मे स्थितां पद्मवर्णां तामिह पक्वये श्रियं चन्द्रां प्रभासां यशराघवन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मेणस्य तां वृणे आदित्यवर्णे तपसो दिधातु वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायायाश्च भाग्या लक्ष्मी
तुमां देवसखत्कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीमाशयाम्यहम् अभूतिमसुवृद्धिं च देवानिर्नुदमे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरे त्वं सर्वभूतानां त्वामिहोपद्मये श्रिया श्रीराममाकोतिं वाचः सत्यमसीमहे पशूनागुरुन्यस्य मयि श्रीश्रयताङ्कषः कर्धमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं भासय मे कुले मातरं पद्ममालिनी आपस्रजन्तु सिद्धानि चित्ते दोषमे गृहे निजदेवे मातरं श्रियं भासय मे कुले आर्द्रां पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः आर्द्रां ह्यकर्णीं लक्ष्मीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः तां महावः जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं प्रबोधं गावो आस्योऽश्वान् भिन्येयं पुरुषाणाम् यश्चित्प्रयतो भूत्वा जुहुयाराज्यमन्वहम् श्रियं पञ्चदशं च श्रीकामः सकलं जपेत् आनन्दकर्दमश्चैव चिकीर्तयति श्रुता ऋषयस्येऽत्र पुत्रः स्वयं पद्मासने पद्मऊरो पद्माक्षे पद्मसम्भवे तन्मां भजस्वपद्माक्षे येन सौख्यम् अश्वदाय जगोदाय धनदाय महाधने धनं मे दुर्दां देवीं सर्वकामार्थसिद्धये पौत्रपौत्रधनं धान्यं हस्तस्वायाभिघोरम् प्रजानां भवसि माता आयुष्मन्दं करोतु माम् धनं वायुर्धनं सूर्योधनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्विने वैनदेय सोमं पिब सोमं पिबतुर्वः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न मात्सर्यं न लोभो न सुमामति भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षन्तु देवि भावरि दिवो अभ्रस्य विद्युतः रोहन्तु सर्ववेदानवब्रह्मद्विषोदरे पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायदाक्षे विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व या सा पद्मासनस्था विपुलकटितटे पद्मभद्रायदाक्षे गम्भीरा वर्तनाभिस्तनभरणहिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणगदितैः हेमकुम्भैः नित्यं सा पद्महस्ता महवसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीर रामेश्वरे राशीभूत समस्त देव वनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविव ब्रह्मेन्द्र गङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वरान् कुतोपासमभीतिमुद्रां करैर्वहन्तीं कमलासनस्तां बालार्ककोटि
विश्वानमृत इह भवति नान्यपन्थाय विद्यते ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वं परमानित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषस्तद्विष्णुपदेवदे पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परोक्षं नारायण परः नारायण परं ब्रह्म तत्त्वं नारायण परः नारायण परो ज्ञाता ज्ञानं नारायण परः यस्य किञ्चित् जगत् सर्वं दृश्यते श्रूयते विवा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेन्द्रं विश्वशम्भवं पद्मकोशप्रदेवाशकं हृदयं चाप्यधोमुखौ अधोनिश्चामृतस्यान्तेनाभ्यामुपरिदृष्टते ज्वालामालावलं भाति विश्वस्यायतनं महतो सन्दलकं शिराभिर्गोलमत्याकोशसन्निगौ तस्यान्ते सुशरकं सोपन् तस्मिन् सर्वं प्रतिष्ठितौ तस्य मध्ये महालक्ष्मीर्विश्वारचिर्विश्वतोमुखः सोऽग्रभुक्तिरन्तिष्ठनाः तेजोद्धारश्यायैरश्मयस्तैर्सदा सन्दापयति देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा व्यवस्थितः नीलको यदमध्यस्था विद्युल्लेखेव भास्करा नीवारशोकवत्तन्वे वेदावास्वत्यनोपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मरहितः विश्वेन्द्रस्वोऽक्षरः परमस्वराट् यो वां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति य एवं वेद योपायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आयतनवान् भवति य एवं वेद योपायतनं वेद आयतनवान् भवति असौ वै तपन्नवामायतनम् आयतनवान् भवति यो मुष्यकपरायतनं वेद आयतनवान् भवति आपो वा आमुष्यकपरायतनम् आयतनवान् भवति एवं वेद योपायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यच्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति एवं वेद योपायतनं वेद आयतनवान् भवति नक्षत्राणि वपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपायतनं वेद आयतनवान् भवति पर्जन्यो वापामायतनम् आयतनवान् भवति पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद यो प्रसयसाहिने नमो वयं वै श्रवणाय कुर्महे समेना
वशकारत्वं चन्द्रत्वं रुद्रत्वं विष्णुत्वं ब्रह्मत्वं यावदे तं तदापो आपो ज्योतिरसोमृतं ब्रह्मभूतभुवस्वरो येषां सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवो ॐ तत्पुरुषाय विद्महे एकदन्ताय धीमहि तन्नो दन्ति प्रचोदयात् ॐ तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्मा प्रचोदयात् वीणापाण्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् दिगम्बराय विद्महे अवधूताय धीमहि तन्नो दत्त प्रचोदयात् साईश्वराय विद्महे सर्वेश्वराय धीमहि तन्नो साई प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ॐ श्री महालक्ष्मीदेवदेवताभ्यो नमो नमः दिव्य वेदोक्त मंत्र पुष्पांजलिं समर्पयामि आत्मप्रदक्षिणां समर्पयामि नमस्कारान् समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणं पदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भव त्राहि मां कृपया देव शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षो परमेश्वर रक्ष रक्षो जनार्दन आत्मप्रदक्षिणां समर्पयामि साष्टांग नमस्कारान् समर्पयामि सरस्वती नमस्कारं చేసుకోండి పురశాసన సాదృష్టావసాద పద్యాంకరాభ్యాం నమోష్టాంగ ఉచ్యతే సాష్టాంగ నమస్కారాन् సమర్పయామి యజమన్ మంత్రహీనం క్రియాహీనం భక్తిహీనం పరమేశ్వర పరమేశ్వరి జనార్దన యత్పూజితం మయా దేవ పరిపూర్ణం తదస్తుతే అనయా ధ్యాన ఆవాహనాది షోడశోపచార సుప్రీత సుప్రసన్న వరదో భవంతు యజమానస సంపూర్ణ శ్రీ ధనమహాలక్ష్మీ దేవి దేవత సంపూర్ణ అనుగ్రహ సిద్ధిరస్తు బృణ్వంతు నిన్వంతు మహంతు తథాస్తు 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 जय बोलो धन महालक्ष्मी देवी माता